श्रीमात्रे नमः। उमासहस्रं सप्तविंशस्तबकः। विधुन्वन्द्वां तानि प्रतिदिशमधर्मं परिहरं छियं व्यातन्वानः सपदि शमयन् दुःखपटलं सहस्राराम्भोजे द्रवमसदृशं मे प्रजनयन् प्रचण्डायाश्चण्ड्यास्थितः सितलेशो विजयते आरीणां शीर्षेषु ज्वलितदवकीलेन्द्रसदृशं विनम्राणां शीर्षेष्वमृतकरबिम्बेन तुलितं विरोधिध्वान्तानां तरुणतरनिप्राभवहरं प्रचण्डायाश्चण्ड्याश्चरणमसतां हन्तु विभवम् भजे भासां शालां निखिलधिषणानां जनिभुवं बलानामाधात्रीं निखिलभुवनेन्द्रस्य दयितां भजन्ते यां गीतैर्मधुसमयमाध्यात्मिकवधू कलालापाहृद्यैर्हयवदनपङ्केरुहदृशः ज्वलन्ति तेजोभिर्महिषमधनेया तव तनुर्लसन्ति लावण्यैर्गिरिशरमणेया तव तनुः विना क्रोधप्रीति न किमपि तयोर्भेदकमभूत् तयोराद्या दुर्गा भवति ललितान्या मुनिनुते सहस्रं भानूनां भवति दिवसानामधिपतेः सहस्रं शीर्षाणां भवति भुजगानामधिपतेः सहस्रं नेत्राणां भवति विबुधानामधिपतेः सहस्रं बाहूनां भवति समये हैमवति ते प्रसन्नो वक्त्रेन्धुर्न च नयनयोः कोऽप्यरुणिमा न कम्पो बिम्बोष्ठे स्मितमपि लसत्काशविशदं सरोजाभः पाणिः किणविहरितः कोमलतमो ज्वलच्छूलं त्वासिज्जननि तव शुम्भाय भयदम् वधे शुम्भस्य सीथव जननीया काचन तनुर्दधानाग्रशक्तिः शशिकिरणसारोपमरुचिः इमां ध्यायं स्मरहरसखी व्याकुलमिदं मनो मे विश्रान्तिं भजति भजतां कल्पलतिके यदि त्वं संहारे पटुरसि सवित्रित्रिजगतस्तदेतत्त्वां याचे सरसिरुहगर्भादिविनुते इमे मे पाप्मानो भगवति नदन्तो बहुविधस्तदेषु प्रख्यातं प्रतिभयतमं दर्शय बलं बिभेदोरः क्रोधात् कनककशिपोरब्धितनया कुचग्रावोल्लीढैरतिशितशिखैर्यः किल नखैः त्वया दत्ता शक्तिर्नरहरिशरीराय जगतां विनेत्रे पुंसेस्मै जननिरणरङ्गस्थलरमे अजेयस्त्रैलोक्यप्रकटितपताकः फलभुजां बिडौजायत्कार गृहपरिचयी पङ्क्तिवदनः सहस्रारं साक्षाद्धृतनरशरीरं तमजयत् तवैवावेशेन प्रियपरशुरम्बद्विजशिशुः त्वदीया सा शक्तिः सकलजगदन्तेऽप्यनलसा पुरा कार्यस्यान्ते तनयमयि हित्वा नृपरिपुम् अवीक्षत् काकुत्स्थं दशमुखकुलोन्माधविधये सहस्रांशुं हित्वा शशिनमिव खस्रे गळतिभा
हृते लोकव्राते भगवति भवत्यैव स पुरा मरिः कीर्तिं लब्धुं चतुरमतिरायाति समये त्वया लोकत्राणे जननि रचिते राक्षसवधाद् यशो वाप्तुं विष्णुर्मिलति च कुतोऽप्येष निपुणः स्वरूपं ते वज्रं वियति रजसां सूक्ष्ममहसा मुपाधिस्ते स्तोमो भवति च पलाकापि तनुभा अरुद्धा ते व्याप्तिर्बलमखिलदत्तं बलनिधेः सहस्रांशस्वस्य प्रभवसि समस्तस्य च शिवे यतः कालव्याजात् पचसि भुवनं वैद्युतमहः प्रभावात् काളിं त्वमयि विदुरतः पण्डितपराः प्रभोः शस्त्रं भूत्वा दहसि यदरिन् वज्रवपुषा प्रचण्डां चण्डीं तद्भगवति भणं त्यक्षय बले अयि त्वामेवेन्द्रं कथयति मुनिः कश्चिदजरे त्वया शास्त्राढ्यं तं भणति तु परस्तत्त्वविदृशिः युवां माता पुत्रौ भगवति विभाज्यौ न भवतस्ततो धीनां द्वेधा विबुधजनगोष्ठीषु गतयः विकुर्वाणा विश्वं विविधगुणभेदैः परिणमद् विधुन्वाना भावान् भुवनगतिरोधाय भवतः वितन्वाना शर्वं चलवदचलं काचिदवितुं विचिन्वाना जन्तोः कृतलवमहिषा विजयते प्रभाभानोर्यद्वद्भवसि सकलस्यापि तपसि प्रचण्डा शक्तिः सत्यखिलभुवनेशस्य तपतः सुधांशोर्ज्योत्स्नेव प्रमदयसि चेतः प्रविशतो भवन्ति भूताधेर्दहरकुहरं मोदलहरी प्रचण्डा गौरीव त्वमसि वसुरुद्रार्कविनुते स भीमः शम्भुर्वा विभुरभयदः पादसुहृदां तयोरेकं रूपं तव सह विभुः खेलति महात्यमुष्मिन्नाकाशे धवलमहिषी क्रीडति परं विभक्ता याद्वेधा त्वमसि गगने शीतमहसस्थधारम्ये बिम्बे ज्वलितललितस्त्रीतनुविधा तयोर्ब्रूहीशाने जननि कतमा मे जननभूः पुरा जन्मन्यासीद्विकटमथवोग्रैव सुषवे दृशोर्भेदाद्दृष्टैर्न भवति भिदा कापि करयोर्न भेदाद्भिन्नं स्यात् कृतमभिविमानैक्यवशतः भिदा तन्वोरेवं न भवति भिधायै तव शिवे वियद्देशे चण्ड्यां सितमहसि गौर्यां च भवति अवच्छिन्नं शीर्षं विदुरखिलदात्र्यागमविदो मनुष्याणां मस्ते बहुलतपसा यद्विदलिते सुषुम्नायां नाड्यां तनुकरणसम्पर्करहिता बहिःशक्त्या युक्ता विगतचिरनिद्रा विलससि उताहो तन्वङ्ग्यां भृगुकुलविधात्र्यां पितृगिरां तनुज्जेन छिन्ने शिरसि भयलोलाक्षि नलिने न्यथास्तेजो भीमं निजमयि यदक्षुद्रमनघं
तदाहुस्त्वामम्बा प्रथितचरिते क्रुद्धशिरसं हुतं धारज्ज्वाला जटिलचटुले शस्त्रदहने तपस्विन्यः कायं भगवति यदाम्बत्वमविशः तदा तस्यः कण्ठप्रगलदसृजः क्रुद्धशिरसः कबन्धेन प्राप्तो भुवनविनुतः कोऽपि महिमा निधिस्त्वत्तो हृत्वा भगवति न लज्जे भुवि सृजन् रसक्षो निर्वाणिस्त्वदमलयशः सौरभजुषः रूपोद्यानात्सूनोत्करमपहरन् भक्तिनटनं वितन्वानस्तस्मै मुहुरुपहरत्सेवक इव दधानः सन्तोषं मनसि सुकवीनामतितरां ददानः प्रत्यग्रं विबुधसदसे भावमलघुं कुलानामुत्साहं सपदि विदधानः शिववधू पराणां शोभन्तां जगति शिखरिण्यो गणपतेः इति श्रीभगवान् महर्षि रमणास्ते वासिनो वासिष्ठस्य नरसिंहसूनोः गणपतेः कृत उमासहस्रे सप्तविंशस्तबकः समाप्तः। ॐ उमायै नमः। ॐ उमायै नमः। ॐ उमायै नमः। ॐ श्रीमात्रे नमः। जय कामाक्षी, जय कामाक्षी।